प्रियाः विद्यार्थिनः, अद्य ईपीजी पाठशालायां भवतां भवतीनां च सर्वेषां सर्वासां हार्दिकम् अभिनन्दनं करोमि। अस्मत्पक्षतः भवतां समेषां कृते स्वागतं चापि व्याहरामि। अहमस्मि राजेन्द्रमिश्रः, साहित्यजगति अभिराजराजेन्द्रमिश्रः इति नाम्ना ख्यातोऽस्मि, ज्ञातोऽस्मि। अद्याहं मदीये व्याख्याने आर्षकाव्येन सह भवतां परिचयं संस्थापयितुं समीहे। किमिदम् आर्षकाव्यं नाम? ऋषेः काव्यम् इति आर्षकाव्यम् एतादृशी कापि व्याख्या सम्भवति। यद्यपि अस्माकं संस्कृतपरम्परायाम् इदमपि उक्तं नान् ऋषिः कविरिति, अर्थात् यावत् कोऽपि कविः समाधिदशां न प्राप्नोति, यावत् ऋषित्वं न प्राप्नोति, तावत् परमार्थतः असौ कविर्न भवति। अतएव कवौ ऋषौ च किमप्यन्तरं न भवति। तथापि ये परमार्थतः ऋषयः आसन्, यथा महर्षिः वाल्मीकिः, महर्षिः कृशद्वैपायन व्यासः, तादृशः कविः स्वकीये वैयक्तिके जीवने कविः न भवति इति वर्तते द्वयोः मध्ये किमपि सूक्ष्मम् अन्तरम्। अतएव आर्षकाव्यशब्देन तस्यैव काव्यस्य बोधो जायते यत् काव्यं प्राचीनपरम्परायाः ऋषिभिः प्रणीतानि वर्तन्ते। तस्यां परम्परायाम् इदानीं तावत् काव्यद्वयं महीयते। प्रथमं वर्तते रामायणं, द्वितीयं च वर्तते महाभारतम्। इदमेव काव्यद्वयम् अधिकृत्य अद्य स्वकीये व्याख्याने अहं किञ्चित् प्रास्ताविकं प्रकटीकर्तुं समीहे। वेदपुराणानन्तरम् आर्षकाव्ययोः रामायणमहाभारतयोः क्रमः समायाति। ग्रन्थरत्नद्वयमिदं सकलकाव्यवाङ्मयमूर्धाभिषिक्तं विश्ववाङ्मयरत्नभूतं च, तत्र न कापि संशीतिः। रामायणं हि आदिकाव्यं समुच्यते। अभिजातसंस्कृतकवितायाः उद्गमबिन्दुः अयं महाग्रन्थः। रामायणे रामकथा वर्तते। रामश्चापि कथायाः अस्याः नायकभूतः समस्त विश्वसंस्कृतेः आदर्शभूतः शलाकापुरुषः अस्ति, यो हि मर्यादापुरुषोत्तमशब्दवाच्यः। रामायणानन्तरं समायाति महाभारतम्। ग्रन्थद्वयमिदं क्रमशः महर्षिणा वाल्मीकिना कृष्णद्वैपायनेन च प्रणीतं क्रमेण। यतो हि प्रणयनकारौ द्वावपि महर्षि, अतएव काव्यद्वयमिदम् आर्षकाव्यम् इत्युच्यते। सम्प्रत्यनयोः विषये क्रमशः विचार्यते मया। अय्यते ज्ञायते अनेन इति अयनं ज्ञानसाधनम् इत्यर्थः। रामस्य अयनम् अर्थात् रामस्य ज्ञानसाधनम् इति ग्रन्थविशेषः रामायणम्। नकारस्य णत्वम् अत्र वर्तते, अर्थात् श्रीरामचरितं वेत्तुं साधनभूतं रामायणम्। रामायणेनैव रामस्य विषये अवगन्तुं शक्यते। इदानीं रामायणस्य रचनाकालम् अधिकृत्य स्वमतं तावत् प्रस्तूयते। भारतीयवाङ्मये रामायणरचनाकालम् अभिलक्ष्य विश्वसनीयं प्रमाणम् उपलभ्यते अनेक महापुराणेषु महाभारते च। प्रायेण सर्वत्रापि अयमेव उल्लेखः समवाप्यते यत्
चतुर्विंशतितम त्रेतायुगस्य द्वापरयुगस्य च संधिकाले रामायणं प्रणीतं जातं महामुनिना वाल्मीकिना। अद्यतः पञ्चदशाधिकैकशतोत्तरत्रिपञ्चाशत्सहस्राधिकद्वात्रिंशल्लक्षाधिकदशकोटिमितवर्षेभ्यः प्राक् रामायणस्य रचना महामुनिना वाल्मीकिना कृता आसीत्। यद्यपि कालावधिः अयं केषाञ्चित् संदिग्धमनसां कृते अविश्वसनीयोऽपि प्रतीयेत, परन्तु एतत् सर्वमपि प्रामाणिकम् एव वर्तते श्रद्धाभिभूतमनसां कृते। रामायणस्य रचनाकारो महर्षिर्वाल्मीकिरपि रामस्यैव समसामयिको वर्तते। तत्समक्षम् एव रामः रावणं निहत्य लङ्काविजयं च कृत्वा अयोध्याम् उपावर्तते। रामस्य राज्याभिषेकानन्तरम् एव असौ कथामिमां प्रणीतवान्। अतएव वाल्मीकेः अपि समयः सर्वथा प्रमाणपुष्टः एव वर्तते। तस्य जीवनकालोपि रामस्य जीवनकालेन सह एव संगच्छते, नात्र कापि संशीतिः। एवं हि ज्ञायते यत् कस्मिंश्चित् सन्ध्याकाले महामुनिर्वाल्मीकिः सन्ध्यासवनाय तमसा नद्यास्तटं प्रतस्थे। तावदेव कश्चित् मांसार्थी निषादो व्याधो निशितशरेण कामकेलिलग्नं क्रौञ्चमेकं बिभ्यधे। सा च क्रौञ्ची अतृप्तकामोपभोगा निहतं स्वसहचरं मृत्युव्यथां नाटयन्तं दृष्ट्वैव महत्क्रन्दनं कृतवती। तस्याः करुणक्रन्दनं श्रुत्वा सहचरवियोगजन्यविवर्तनं च तस्याः निर्वर्ण्य अकस्मादेव क्रोधोद्धुरस्य महर्षेः वाल्मीकेः मुखात् शापस्वरोऽयं प्रकटितः। मा निषाद प्रतिष्ठां त्वमगमः शाश्वती समाः यत् क्रौञ्च मिथुनादेकम् अवधीः काममोहितं। तथा हि व्याधं शप्त्वा वाल्मीकिर्निजाश्रमं प्रत्यावर्तत। परन्तु प्रगाढ़ शोक संतप्तोऽसौ जातः। बारं चिन्तितवान् स्वमनसि, हन्त कस्मान् मया असौ निषादः शप्तः। स तु मांसभक्षकः निजोदर पूरणाय पशुपक्षिवधं नित्यमेव करोति, को नु तत्र दोषः। स तु निजे व्यवसाये एव निरतः आसीत्, न मया सौ शप्तव्यः आसीत्। हा दैव, किमिदं मया अनुष्ठितं, किमिदं मया कृतम्। एवं चिन्तयत्येव महामुनौ चतुर्मुखो ब्रह्मा अकस्मादेव समक्षम् आययौ। सस्नेहं प्रोवाच च, महामुने चिंता न कार्या, मत्प्रेरणया एव वाणीयं ते प्रस्फुटाभूत्। नायं हृदय शोकः अन्यथा ग्राह्यः, शोकोयमेव ते श्लोकोऽस्ति संजातः। सम्प्रति अनेनैव छन्दसा अनयैव वाण्या भवान् रघुनन्दनस्य परमेश्वरावतारस्य रामस्य चरितवर्णनं करोतु। वाल्मीकिः सविनयम् ऊचे, प्रभो कथमिदं सम्भवति। राघव विषये नाहं सम्यक्तया अवैमि। इदानीम् एव असौ रावणं निहत्य अयोध्याम् उपगतोऽस्ति। व्यतीतघटनास्तु काश्चित् जानामि, अवश्यं जानामि तस्य जीवनस्य, तथापि साकल्येन तच्चरितम् अहं नैव वेद्मि। तत्कथं तं महामनसम् उपश्लोकयितुं क्षमो भविष्यामि। परमेष्ठी ब्रह्मा भूयोप्याह, महर्षे श्वः प्रातरेव मम मानसपुत्रो देवर्षिर्नारदो भवन्तम् उपगम्य राघव विषये महता विस्तरेण वक्ष्यति। अन्यच्च यत् किमप्यवशेक्ष्यते तत्सर्वं ममाशीः प्रभावेण भवदन्तराले स्वतः प्रकाशितं भविष्यति। हे महर्षे, काव्येऽस्मिन् न ते वाक् अनृता भविष्यति। रामेण सीतया वा यत्किमपि गुह्यं मनस्यपि चिन्तितं तदपि हस्तामलकवत् ते प्रत्यक्षगोचरं भविष्यति। किंच यावत् पृथिव्यां वहन्ति नद्यः, यावच्च विलसन्ति महीधराः, तावत् त्वद्विरचिता इयं रामकथा
लोकेषु प्रचरिष्यति इति ममाशीः। इत्यभिधाय परिसान्त्य च अंतर्हिते पद्मसंभवे सति परेद्युः एव देवर्षिर्नारदः समाययौ। तं समभिनन्द्य परिपूज्य अपृच्छत महामुनिः, हे प्रभो, कोन्वस्मिन् साम्प्रतं लोके नायकरूपेण प्रतिष्ठापयितुं योग्यः? एवं पृष्ठे सति देवर्षिर्नारदो दशरथनन्दनस्य रामस्य गुणकदम्बकं श्रावयामास। व्यूढोरस्कस्य महाबाहोः महाधनुधरस्य मर्यादापुरुषोत्तमस्य रामस्य सुचरितं विस्तरेण श्रुत्वैव वाल्मीकिः रामकथाप्रपञ्चने निरतोऽभूत्। स हि षट्काण्डात्मकं 24 श्लोकसहस्रात्मकं रामायणं पौलस्त्यवधाख्यं प्रणीतवान्। प्रणीय च रामस्यैव यमजौ पुत्रौ लवकुशौ ब्रह्मचारिणौ स्वशिष्यौ ग्राहयामास। तौ च कलं जगतुः काव्यमिदं बहुषु अवसरेषु। अनेन प्रकारेण वाल्मीकि रामायणस्य रचना जाता, लोके च प्रचारः प्रसारः संजातः। रामायणं प्रारभ्यते अयोध्यावर्णनेन। महाराजस्य दशरथस्य बलवीर्यपराक्रमादिप्रशंसानन्तरं समायाति तदपुत्रताप्रसङ्गः। महर्षिणा ऋष्यशृङ्गेण पुत्रेष्टियज्ञः सम्पाद्यते। यज्ञान्ते यज्ञपुरुषोऽपि प्रकटीभवति दिव्यचरुहस्तः। तच्चरुं भक्षयित्वैव तिस्रोऽपि राज्ञः गर्भवत्यो जायन्ते। यथावसरं महाराजस्य दशरथस्य गृहे जायते प्रादुर्भावः चतुर्णां दारकाणां। ते च सन्ति क्रमेण रामः, भरतः, लक्ष्मणः, शत्रुघ्नश्च। रामः कौशल्यानन्दनः ज्येष्ठपुत्रः, भरतोऽपि कैकेयीगर्भजातः अवरः, लक्ष्मणशत्रुघ्नौ च सुमित्रापुत्रौ कनिष्ठौ। विश्वामित्रयज्ञरक्षार्थं रामलक्ष्मणौ तेन सह गच्छतः। तत्र च राक्षसीं ताटकां तत्पुत्रं सुबाहुं च हिनस्ति रामः। मारीचं चापि द्वितीयं भ्रातरं दूरे द्वीपान्तरे क्षिपति रामः स्वकीयेन बाणेन। तदनन्तरं द्वावपि भ्रातरौ गुरुणा कौशिकेन सार्धं मिथिलायात्रां सम्पादयतः। मार्गे च भगवतीं भागीरथीं पश्यतः तदवतरणकथाञ्च शृणोति रामः सलक्ष्मणः गुरुमुखात्। ततश्च तौ महर्षेः गौतमस्य समुत्सन्नं जनशून्यम् आश्रमम् उपयातः। गौतमप्रियायाः अभिशप्तायाः पाषाणवत् स्थितायाः अहल्यायाः उद्धारं प्रतिष्ठां च तत्र कुरुते राघवः गुरुपदेशेन। अन्ते च तौ मिथिलापुरीम् उपयातः। एतदनन्तरं समायाति रामस्य राज्याभिषेकप्रसङ्गो, यत्र मध्यमराजमहिषी दुर्मतिः कैकेयी दास्या मंथरया शिक्षिता सती प्रत्यवायभूता तिष्ठति। सा राज्याभिषेकं याचते भरतपक्षे। भरतः तस्याः एव कुक्षिजातः पुत्रः वर्तते। रामाय च सा अभिलषति 14 वर्षात्मकं वनवासं। रामः प्रतिष्ठते वनं, स सीतः स लक्ष्मणश्च। पुत्रवियोगकातरो दशरथोऽपि प्राणांस्त्यजति। वने रामप्रिया सीता लंकापतिना रावणेन अपहृते। रामोऽपि सुग्रीवादीन् कपीन् सहायान् विधाय सेतुं च निर्माय सागरम् उल्लङ्घ्य तुमुलसङ्ग्रामे रावणस्य वधं करोति। ततश्च लंकानिर्पासने विभीषणं तदनुजं प्रतिष्ठाप्य यशस्वी सन् पुष्पकविमानाधिरूढ़ो रामः अयोध्यां प्रत्यावर्तते। स च कुलगुरुणा वसिष्ठेन राज्यासने प्रतिष्ठाप्यते। एवं ही प्रवर्तते रामराज्यम्, एवं ही समाप्यते आदिकाव्यमिदम्। सेयं संक्षिप्ता रामकथा अत्र मया वर्णिता, परन्तु
वाल्मीकि मुखान् निर्गता इयमेव रामकथा सहस्रधारताम् उपययौ अवान्तरकाले। यदि गणना क्रियेत तर्हि प्रारंभतः इदानीं यावत् संस्कृत भाषायां रामकथाम् अवलम्ब्य 56 मितानि महाकाव्यानि, 80 मितानि खण्डकाव्यानि, 40 मितानि नाटकानि, 20 मितानि च प्रकीर्णानि काव्यानि प्रणीतानि वर्तन्ते। तत्सर्वं मया स्वकीये पृथक् शोधपत्रे अन्यत्र तावत् प्रकाशिते। तस्य शोधपत्रस्य नाम वर्तते वाल्मीकीय रामकथा उद्भव एवं विकास। इदं शोधपत्रं मम ग्रन्थे संधान सिन्धु नाम्नि संकलितः वर्तते। भगवतो रामस्य चरित्रे समेषाम् एव सांसारिक सम्बन्धानां सौम्यतमं चित्रणं वर्तते। सः अस्ति सर्वोत्तमः पुत्रः, सर्वोत्तमः पतिः, सर्वोत्तमः अग्रजः, सर्वोत्तमः सखा, सर्वोत्तमः सपत्नः, सर्वोत्तमः स्वामी, सर्वोत्तमः प्रजानुरञ्जको नरपतिश्च। प्रायेण जनाः मर्यादानां निर्माणार्थं प्रयतन्ते, आरोपितान् अपि धर्मान् निर्वहन्ति यशोलोभात्, परन्तु दशरथनन्दनो रामो नाभिनयति न वा अन्यथा आचरति कीर्त्यर्थं। वस्तुतः तस्य सहजाः नैसर्गिकाः एव व्यवहाराः तं मर्यादा पुरुषोत्तमं विदधति। रामोऽस्ति अतीव लोकप्रियः, तथापि पितृवचनं समादृत्य असौ राज्यासनं समर्पयति अनुजाय भरताय। भरतेन बहुशः सम्प्रार्थितोऽपि चित्रकूटे राज्यासनं न स्वीकरोति। स खलु निषादकुलोत्पन्नं गुहमपि सुहृदं मत्वा प्रगाढम् उपगूहते। जटायुषं पक्षिजातीयम् अपि पितृसखायं मत्वा स्वहस्ताभ्याम् एव तस्य दाहादिकं कर्म सम्पाद्य और्ध्वदेहिकं सम्पादयति। महर्षिर्मतङ्गः यद्यपि अन्त्यजकुलोत्पन्नः, तथापि तं प्रति आत्मनः समादरभावं प्रकटयितुं रामः तदाश्रमं गच्छति। तच्छिष्यां शबरीं च संभावयति। वानरराजं सुग्रीवं संकटग्रस्तम् उद्धर्तुं रामः प्रयतते। अत्याचारिणं पापकर्माणं वालिनं च एकेनैव शरेण निहन्ति। अहो नु रामस्य चरित्रे कियन्तः सद्गुणाः वर्तन्ते। यद्यपि नृशंसेन रावणेन अपहृता सीता, या खलु रामस्य प्राणप्रिया पत्नी आसीत्, तथापि रणभूमौ निहते सति तस्मिन् लोकरावणे रावणे तदौर्ध्वदैहिकं कर्मसादरं सम्यक् सम्पादयितुं रामः सौमित्रिं लक्ष्मणं निर्दिशति। मरणान्तं हि वैरम् इत्यभिधाय। अनेन राघवस्य महासत्वता, निरहंकारता, समदर्शित्वं चेति दुर्लभाः मर्त्यगुणगणाः प्रत्यक्षम् अवलोकयितुं शक्यन्ते। यवद्वीपस्य महाकविर्योगेश्वरः ख्रीस्तनवम शतकस्य अन्ते महाराजस्य बलितुङ्गस्य संरक्षणे स्वकीयं कालजयी काव्यं महाकाव्यं रामायणककवीनं प्रणीतवान्, यस्मिन् 26 मिताः सर्गाः वर्तन्ते। 8,700+ मितानि च पद्यानि सन्ति। कथा इयम् अतीव रुचिरा मधुरा सती भट्टिकाव्यम् अनुहरति। यथा महाकविर्भट्टिः शरत् ऋतोः वर्णनं कुर्वन् कथयति, न तज्जलं यन्न सुचारु पंकजं, न पंकजं तद्यदनीलषट्पदं, न षट्पदोऽसौ न जुगुञ्जयः कलं, न गुञ्जितं तन्न जहारयन्मनः। यवद्वीपीयः कविः योगीश्वरोऽपि तामेव परिपाटीं समाश्रयन् तमेव अलङ्कारं प्रयुञ्जानः सोऽपि तावत् कथयति। मलय मिश्रित संस्कृत भाषायां या खलु कविभाषा इत्युच्यते। पश्यन्तु तावत्
सक्वेह निकंतलग तन्हन तन्पतुंजुं तुंजुंय तन्हन कुरंग पदमेसि कुंभं कुंभंय कप्प मुनि तन्हन तन्पशब्द शब्दन्य कर्ण सुख तन्हन तन्मनोज्ञ कीदृशी तावत् रुचिरता वर्तते अस्मिन् पद्ये यादृशः पदबन्धः वर्तते महाकविर् भट्टेः तादृशः एव पदबन्धः वर्तते योगीश्वरस्यापि स एव अलङ्कारः वर्तते। एवं हि वाल्मीकि विरचिता रामायण कथा विश्ववाङ्मयस्य अजरा अमरा च कृतिः वर्तते। अस्मादेव कारणात् उक्तं महाकविना क्षेमेन्द्रेण स वः पुनातु वाल्मीकेः काव्यामृतमहोदधिः ओंकारीव वर्णानां कवीनां प्रथमो मुनिः। इदानीं द्वितीयम् आर्षकाव्यं महाभारतम् अधिकृत्य प्रस्तौमि स्वकीयं वाचिकं। द्वितीयम् आर्षकाव्यं वर्तते महाभारतं। ग्रन्थरत्नमिदं महर्षिणा कृष्णद्वैपायनेन व्यासेन प्रणीतं। कथं प्रणीतं, कियता कालेन प्रणीतम् इत्यस्मिन् विषये महाभारते एव पद्यमिदम् अवाप्यते। त्रिभिर्वर्षैः सदोत्थायी कृष्णद्वैपायनो मुनिः महाभारतमाख्यानं कृतवानिदमुत्तमम्। एवं खलु श्रूयते यन्महाभारत युद्धे समाप्ते सति कदाचित् महाराजेन परीक्षितेन प्रार्थितः सन् भगवान् वेदव्यासः जय नामकं स्वकाव्यं तं श्रावयामास। इदं काव्यम् 800 श्लोकात्मकम् आसीत्। महाभारत युद्धानन्तरं 36 वर्षाणि यावन् महाराजो युधिष्ठिरः पृथ्वीं शासितवान्। ततश्च अभिमन्युपुत्रः परीक्षितो राजा बभूव। तस्मिन्नुपरते सति सहसा जन्मेजयः तत्सूनुः शासनं चकार। इदानीं 60 वर्षाणि व्यतीतानि महाभारतसमरस्य। तावदेव जन्मेजयः पितृनिधनविषये श्रुतवान् यत् तक्षको नागो महाविश्ववैद्येन काश्यपेन निवारितोऽपि सन् तम् उत्कोचादिभिः परितोष्य निवर्त्य च राजानं धर्मकल्पतरुभूतं निर्बन्धवशादेव दष्टवान्। तत्करुणवृत्तं निशम्यैव जन्मेजयः सर्पासहिष्णुः सन् रोषेण प्रजज्वाल। स च नागानां समूलोच्छेदनार्थं दारुणं सर्पसत्रं सम्पादयितुम् ईयेष। अस्मिन्नेवावसरे जन्मेजयेन वृषम् अनुरुद्धः सन् भगवान् कृष्णद्वैपायनः जयसंहितां भूयोऽपि श्रावयितुं स्वशिष्यं वैशम्पायनम् आदिदेश। वैशम्पायनो जयसंहिताम् एव भारतकथा नाम्ना प्रस्तुतवान्, या वृद्धिम् अवाप्य 24 श्लोकात्मिका जाता। लौमहर्षणिः उग्रस्रवाः सूतोऽपि तां कथां तत्रैव सर्पसत्रे वैशम्पायन मुखात् अश्रौषीत्। समाप्ते च नागयज्ञे यदा पर्यटन उग्रस्रवाः नैमिषारण्यम् आजगाम तदा कुलपतेः शौनकस्य प्रार्थनया असौ तामेव विलक्षणां रसभरितां भारतकथां भूयोऽपि श्रावितवान् ऋषिमण्डलम्। लोमहर्षणपुत्रः कुलपरम्परयैव सूतः अर्थात् कथावाचकः आसीत्। अतएव असौ उपाख्यानप्रचुरां युद्धवर्णन पुनरावृत्तां भारतकथां श्रावितवान्, येनासौ भारतकथा सम्प्रति 100 श्लोकात्मिका जाता। अस्यां कथायाम् उपाख्यानानां संख्या बंघीयसी जाता। पदे पदे उपाख्यानानि समायातानि। अतएव कथायाः स्वरूपं वृद्धिम् उपगतम्। कथायाः गुरुत्वात् एव सम्प्रति इयं भारतकथा महाभारतकथा संजाता। एवं हि 25 वर्षान्तराले एव अस्याः कथायाः रूपत्रयं संजातं। तद्यथा प्रथमं तावत् जयसंहिता या आसीत् 800 श्लोकात्मिका। इयं संहिता व्यासेन प्रोक्ता आसीत्।
द्वितीया आसीत् भारत संहिता 24,000 श्लोकात्मिका वैशंपायनेन प्रोक्ता और तृतीया आसीत् महाभारत संहिता 1,00,000 श्लोकात्मिका लौमहर्षणि सूत प्रोक्ता। एवं ही अस्याः कथायाः रूपत्रयं तावत् समवाप्यते। सम्प्रति महदिदं संकटम् आपतितं कथायाः वर्णने विरामस्तु न भवेत्। कथायाः वर्णने विरामस्तु क्वाचित्कः अपरिहरणीयः एव आसीत्, तथापि उपायः चिचिन्त भगवता व्यासेन। एवं ही महाभारतमस्ति जयकथायाः बृहत्तमं रूपम्। भगवान् श्रीकृष्णोऽपि भारत शब्देनैव वारं वारं सम्बोधयति अर्जुनं। तद्यथा यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। एवं ही भरतवंशिनां राज्ञां कथाभूतत्वात् काव्यमिदं भारतं जातं। गुरुत्वात् विस्ताराच्च अन्ते तदेव महाभारतम् अपि ख्यातं बभूव। महाभारतं यद्यपि गृहयुद्धाख्यानं वर्तते, गृहयुद्धाख्यानमात्रम् इत्यपि तावद् वक्तुं शक्यते, तथापि मानवचिन्तितः न कोऽपि एतादृशः विषयः प्रमेयो वा यः एतस्मिन् निबद्धो न स्यात्। ततः एव विविधसूचनानाम् अयं ग्रन्थः विश्वकोशः एव अङ्गीकृतः पाश्चात्य विद्वज्जनैः। एन इनसाइक्लोपीडिया ऑफ डिफरेंट इन्फॉर्मेशंस आङ्ग्लभाषायां। महाभारते स्वयमपि रहस्यमिदं प्रकाशितं वर्तते यत् अस्मिन् ग्रन्थे न वर्तते यो विषयः स भारतराष्ट्रे एव न वर्तते। यन्नेहास्ति न तत् क्वचिदिति, यन्न भारते तन्न भारते इति। किंच एवमुच्यते धर्मे अर्थे च कामे च मोक्षे च पुरुषर्षभ यदि हास्ति तदन्यत्र यन्नेहास्ति न तत् क्वचित्। एवं ही महाभारतस्य महाविषयत्वं तस्य महावाक्यता वा लोकसिद्धैव वर्तते, तत्र न कापि संशीतिः। इतिहासकाव्य समन्वितेऽस्मिन् महाग्रन्थे सन्ति 18 पर्वाणि। आदि सभा वनोद्योग भीष्म द्रोण कर्ण शल्य सौप्तिक स्त्री शांति आश्रमवासिक स्वर्गारोहणादीनि यानि ही स्वनामनैव तत्तत्पर्वणः प्रतिपाद्यं प्रकटयन्ति प्रकाशयन्ति च। किंच उपपर्वणामपि विधानं सन्दृश्यते। अत्र एकस्मिन्नेव महापर्वणि लघुप्रसंगानुसारेण बहूनि उपपर्वाण्यपि तावद् वर्तन्ते, तानि शतसंख्याकानि परिगणितानि। एवमप्युच्यते यत् महाभारतयुद्धस्य प्रत्यक्षदर्शी अतीन्द्रियज्ञानसम्पन्नः सम्प्राप्त योगज प्रत्यक्षसिद्धिः भगवान् कृष्णद्वैपायनः नित्योत्थायी 3 वर्षैः इमां कालजयिनीं कथां चकार। अस्याः कथायाः वक्ता आसीत् कृष्णद्वैपायनो व्यासः, लेखकश्चासीत् शिवपार्वतीपुत्रो गणेशः। मध्ये मध्ये विश्रमम् अवाप्तुं विच्छेदभयाक्रान्तः सन् भगवान् व्यासः कूटश्लोकान् अपि प्रोवाच। यावद् गणपतिः तेषां कूटश्लोकानाम् अर्थानुसन्धानं कुरुते स्म तावदेव व्यासः कथायाः पुरोवर्तिनम् अंशं निश्चितवान्। कूटश्लोको यथा विराटपर्वणि गोहरणप्रसंगे यथा वा भीष्मशिखण्डी युद्धप्रसंगे भीष्मवचनमिदम् अर्जुनस्येमे बाणाः नेमे बाणाः शिखण्डिनः कृन्तन्ति मम गात्राणि माघमासे गवा इव। यथा वा द्रोणाचार्यस्य भीष्मपितामहः प्रति वाचिकम् इदं, हे नदीज लंकेश वनारिकेतुः अंगनावेशधरः अयं किरीटी हत्वा वयं नेष्यति चाद्य गावः। आपाततः पदबन्धोऽयम् अशुद्ध एव प्रतीयते, परन्तु कूटश्लोकोऽयं वाक्यमिदम् आपाततः सर्वथा दुर्व्याख्येयं, क्वचिदपि पदमैत्री नावलोक्यते, परन्तु कृतेपि बौद्धिके व्यायामे सर्वं स्पष्टं जायते। यथा नदीजो गंगापुत्रः भीष्मः लंकेशस्य रावणस्य वनं
तस्य अरिः हनुमान् स एव केतुः केतौवा यस्य अर्थात कपिध्वजः सव्यसाची अर्जुनः अंगनावेशधरः अर्थात बृहन्नलावेशेण स्थितः एवमेव भारते क्वचित् क्वचित् कूटश्लोकाः न्युक्ताः दृश्यन्ते। इदानीं तावत् महाभारतकथायाः किञ्चित् वैशिष्ट्यम् अहं प्रस्तौमि। महाभारतं वर्तते धर्मदर्शनव्यवहारशास्त्राणां त्रिवेणी। अस्मिन् ग्रन्थे सर्वशास्त्राणां सर्वकलानां मन्त्रतन्त्राणां कार्यानुष्ठानानां भुवनसंक्षेपादि संदर्भाणां बृहती चर्चा अवाप्यते। वस्तुतः ग्रन्थोऽयं जीवनस्य उच्चावचतायां विश्वासं दृढयति। मानवजीवनमिदं वर्तते अनवरत संघर्ष कथामयम् इति संकेतयति महाभारतं। विदुरनीतिः कणिकनीतिः सनत्सुजातीयं श्रीमद्भगवद्गीतेति च विश्ववाङ्मयामृतभूताः अनेके ग्रन्थाः महाभारतस्यैव अंगभूताः तिष्ठन्ति। महाभारतं धर्मस्य विविधस्वरूपं प्रतिपाद्य प्रत्येकमपि दृढतया समर्थयते। न केवलं शाश्वतधर्मः एव जीवने अनुपालनीयः, क्वचित् अधर्मोऽपि धर्मः एव जायते। अतएव अवसरापेक्षया धर्मोऽपि अधर्मः अधर्मोऽपि वा धर्मो जायते इति निर्दिशति महाभारतं। तद्यथा अनृतं मिथ्याभाषणं भवत्येव पातकमूलं, तथापि भीष्मपितामहो युधिष्ठिरं बोधयति न नर्मयुक्तं वचनं हीनस्ति न स्त्रीषु राजन्न विवाहकाले प्राणात्यये सर्वधनापहारे पंचानृतान्याहुरपातकानि। धर्मस्य सन्त्येव विविधरूपाणि, तत्र शाश्वतो धर्मः यः त्रिकालसिद्धो भवति अपरिवर्तनीयश्च भवति, परन्तु शाश्वत धर्मः एव एकमात्रं धर्मः न वर्तते। धर्मस्य अन्यान्यपि तावद् रूपाणि समाजे प्रचलितानि भवन्ति। महाभारतस्य सर्वाण्येव पात्राणि स्वयमेव धर्मस्य विवर्तान् एतान् प्रथयन्ति स्वचरित्रेणैव। कर्णोऽपि सूर्यपुत्रः सन्नपि कौन्तेयः सन्नपि आजीवनम् आभिजात्य शूलं भुनक्ति। द्रोणाचार्यः भीष्मो वा दुर्योधनपक्षं गृह्णीतः विवशीभूयैव तदन्नग्रहणमहिम्नैव। एवं हि महाभारते मानवजीवनस्य शतसहस्रविवर्ताः वा धर्मसङ्कटपदवाच्याः परिस्थितयो वा समुत्पन्नाः दृश्यन्ते। पुत्रोत्पादने अक्षमः पाण्डुः संतप्तो दृश्यते। सत्यवती प्रेमासक्तहृदयः शन्तनुः पुत्रं प्राप्तयौवनं दृष्ट्वा तत्पितुः अर्थात सत्यवत्याः पितुः दाशराजस्य प्रस्तावं स्वीकर्तुम् अक्षमो व्यथते। महाराजो द्रुपदः स्वकन्यां द्रौपदीं पंचभिः पाण्डवबन्धुभिः सार्धं परिणेतुम् अधर्मम् अनुभवति। मद्रराजः शल्यः माद्याः भ्राता सन्नपि युधिष्ठिरादीनां मातुलः सन्नपि दुर्योधनातिथ्यवशीकृतः युद्धे तत्पक्षं गृह्णाति। कृष्णो धर्मयुद्धनियमं जानन्नपि दुर्योधनस्य ऊरुभञ्जनार्थं भीमं प्रेरयति। एकमेव अभिमन्युं षड्मिताः महारथिनः सम्भूय घातयन्ति चक्रव्यूहे। इत्येवं महाभारते पदे पदे जीवनस्य विसङ्गतयः परिलक्ष्यन्ते, परन्तु वर्तते तासां सर्वासां समाधानं। जीवन समस्यानां समाधानान्वेषणमेव प्रतीयते महाभारतस्य एकमात्रं लक्ष्यं। रामायणं महाभारतं च उभयमपि परवर्ती संस्कृतसाहित्यस्य स्रोतोभूतं। प्रायेण सर्वाण्यपि महाकाव्यानि खण्डकाव्यानि रूपकाणि च रामायणाश्रितानि महाभारताश्रितानि वा। भासेनैव प्रथमकविना कर्णभारम् इति दूतवाक्यम् इति पंचरात्रम् इति ऊरुभङ्गम् इति दूतघटोत्कचम् इति बालचरितम् इति सर्वे प्रायेण महाभारतकथातः एव सर्वाणि संकलितानि वर्तन्ते। तेन भट्टनारायणप्रणीतं वेणीसंहारनाटकं तु संक्षिप्तमहाभारतम् एव प्रतीयते। राजशेखरप्रणीतं प्रचण्डपाण्डवमपि
इतः ततः एव तावद् गृहीतं वर्तते। एवमेव रामायणे हि करुणो रसः इति मनुते स्वयं आनंदवर्धनोपि ध्वन्यालोककारः। परन्तु आपाततो युद्धप्रायस्य महाभारतस्यापि अंगीरसः शान्तः एव इति प्रतिपादयति भारतमंजर्याम् आचार्यक्षेमेन्द्रः इत्यहो आश्चर्यम्। वस्तुतः समाप्ते सति वैरमूले युद्धे शान्तिः एव अवशिष्यते। अतएव शान्तरसः एव महाभारतस्य प्रधानरसः इत्यत्र न कापि विप्रतिपत्तिः। इदानीं विषयसंग्रहः मया क्रियते। यथा प्रोक्तं मया यत् यद्यपि महाभारतं रामायणं च मूलतः काव्यम् एव वर्तते, परन्तु उभयोः कृते क्वचित् क्वचित् इतिहाससंज्ञापि तावत् प्रयुक्ता वर्तते, क्वचित् तावत् पुराणसंज्ञापि पुरावृत्तसंज्ञापि एतयोः ग्रन्थयोः कृते प्रयुक्ता। एवं खलु प्रतीयते यथा प्राचीनकाले काव्येतिहास पुराण शब्दानां मध्ये किमपि बृहदन्तरं नासीत्, यत् केवलं प्राधान्यवशात् तेषां पृथक् संज्ञा प्रदत्ता वर्तते। यत्र काव्यस्य प्राचुर्यम् आसीत् तत् काव्यं जातं, परन्तु काव्यस्य प्राचुर्ये सत्यपि इतिहासतत्त्वमपि तत्र आसीत्, पुराणतत्त्वमपि तत्र आसीत्। एवमेव पुराणेषु पुराणतत्त्वं तावत् प्राधान्येन समागतं, धार्मिकी दृष्टिः तत्र समागता, कर्मानुष्ठानार्थं तेषाम् आयोजनं तावत् प्राधान्यम् उपगतं। तत्र ऐतिह्यतत्त्वं काव्यतत्त्वं वा अप्रधानमेव आसीत्। अनेनैव प्रकारेण इतिहासग्रन्थेपि ऐतिह्यतत्त्वम् एव तावत् प्राधान्येन समागतम्। एवं हि प्राधान्येन व्यपदेशाः भवन्ति इति यः नियमः वर्तते अस्माकं साहित्ये, तस्य तावत् अनुपालनम् अत्र दृश्यते। परन्तु रामायणे महाभारते चापि भारतीयसंस्कृतेः यादृशं चित्रणं वर्तते, भारतीयधर्मस्य, भारतीयसमाजस्य, भारतीयपरम्परायाः समग्रस्यापि भारतस्य यादृशं चित्रणं वर्तते, तेन तावत् वक्तुम् उचितं प्रतीयते यत् ग्रन्थद्वयमिदं भारतस्य प्रतिनिधिभूतम् एव। अनेन प्रकारेण अनयोः ग्रन्थयोः अध्ययनम्, अनयोः ग्रन्थयोः परिशीलनं प्रत्येकं भारतीयस्य कृते सर्वथा अनिवार्यं वर्तते। यतो हि महाभारतम् अपठित्वा रामायणम् अपठित्वा भारतस्य यत् अतीतं वर्तते तस्य अतीतस्य ज्ञानं भवितुं सर्वथा अशक्यमेव। इत्युक्त्वा अहं विरमामि। भवद्भिः सर्वैः सावधानमनोभिः मदीयं व्याख्यानमिदं श्रुतम्, अतएव भवतां कृते सस्नेहं दीयन्ते तावत् धन्यवादाः।